अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ आदौ मुख्याः वार्ताः। लोकसभा निर्वाचनस्य पञ्चमचरणार्थं मतदानं श्वः। 6 राज्यानाम् अथ केन्द्रशासितप्रदेशद्वयस्य 49 आसनेषु मतदानानि अनुष्ठास्यन्ते। निर्वाचन आयोग पक्षतः तावत् सज्जताः सर्वाः विधीयमानाः। लोकसभा निर्वाचनस्य षष्ठचरणार्थं निर्वाचनप्रचारः सवेगं जायमानः। प्रधानमन्त्री नरेन्द्र मोदी अद्य झारखण्ड पश्चिमबङ्गालयोः कुर्यात् निर्वाचनप्रचारम्। भाजपेति दलस्य राष्ट्रियजनतान्त्रिकसंयुत्याः च वरिष्ठप्रचारकाः अपि निर्वाचनप्रचारे सन्ति तत्पराः। अमित शाहः उत्तरप्रदेशे बिहारराज्ये अथ JP नड्डाः हरियाणाराज्ये मतदातॄन् सम्बोधयेताम्। योगी आदित्यनाथः नीतीशकुमारः अथ अन्ये नेतारः अपि प्रचारकार्ये सन्ति रताः। विपक्षेण अपि निर्वाचनप्रचारः सवेगं समाचर्यमाणः। कांग्रेस नेता राहुल गान्धी अथ सपा इति दलस्य प्रमुखः अखिलेश यादवः प्रयागराजस्थले कुर्यातां संयुक्तजनसभाम्। तावत् RJD इति दलस्य नेतुः तेजस्वी यादवस्य बिहारराज्ये अनुक्रमं जनसभा समायोजनम्। देशस्य उत्तर-पश्चिम-मध्यपूर्ववर्तिषु भागेषु प्रचण्डनिदाघलहर्याः सम्भावना। राजस्थान, पञ्जाब, हरियाणा, दिल्ली प्रदेशेषु इतोपि उष्णतासंवर्धनस्य अनुमानम्। तत्रैव दक्षिणप्रायद्वीपे अतिवृष्टेः पूर्वानुमानम् अभिव्यक्तवान् ऋतुविज्ञानविभागः। अथ क्रीडावार्तासु एलोर्डा इति मुष्टिविश्वचषकप्रतियोगितायां भारतस्य प्रभुत्वपरं मुष्टिप्रहरणम्। निखत, जरीन, मीनाक्षी इत्येताभ्यां जितं स्वर्णपदकम्। भारतेन तावत् आहत्य 12 पदकैः समं कृतं स्वाभियानं समाप्तम्। साम्प्रतं विस्तृतीकृताः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य झारखण्ड पश्चिमबङ्गाल राज्ययोः निर्वाचनसभाः सम्बोधयेत्। अत्र क्रमे सर्वादौ प्रधानमन्त्री झारखण्डस्य जमशेदपुरे जनसभाम् उद्बोधयेत्। तत्रैव पश्चिमबङ्गालस्य पुरुलिया, बिष्णुपुर, मेदिनीपुरेषु प्रधानमन्त्री 3 जनसभाः समाचर्य स्वदलाय समर्थनं प्रदातुं मतदातृवर्गम् अध्यर्थयेत्। ध्येयास्पदम् एतत् यत् उक्तराज्यानां सकलेषु अपि सृष्टेषु लोकसभासनेषु मे मासस्य 25 दिनाङ्के मतदानम् अनुष्ठास्यते। प्रधानमन्त्री नरेन्द्र मोदी दिवसेषु एषु निर्वाचनप्रचारक्रमे अतीव व्यस्तः। ह्यः तावत् प्रधानमन्त्री हरियाणाराज्ये अपराह्णे जनसभाः सम्बोधितवान्। तत्र आदौ असौ अम्बालानगरे जनसभां सम्बोध्य सोनीपतनगरे जनसभां विहितवान्। सोनीपतनगरे भाजपा इत्येतस्य दलस्य साम्मुख्यं कांग्रेसदलीयेन सत्पाल ब्रह्मचारी इत्येतेन सह अस्ति। प्रधानमन्त्री नरेन्द्र मोदी ह्यः एव दिल्ल्यामपि भव्ये निर्वाचनप्रचारे व्यस्तः लक्षितः। ध्यातव्यमेतत् यत् पूर्वोत्तरदिग्वर्तिन्यां दिल्ल्यां प्रधानमन्त्री नरेन्द्र मोदी सांसदस्य मनोज तिवारी इत्यस्य पक्षे प्रचारं विहितवान्। प्रथमवारम् इण्डी इत्येतस्याः संयुतेः कन्हैया कुमारः मनोज तिवारी विरुद्धम् एतस्मात् लोकसभासनात् प्रतिस्पर्धते। ज्ञातव्यमस्ति यत् मनोज तिवारी इत्यसौ पूर्वं 14,200 अथ 19,200 च लोकसभा निर्वाचनक्रमे इतः अवाप्तप्रचण्डविजयः आसीत्। लोकसभा निर्वाचनस्य आगामि चरणेभ्यः राजनीतिकदलानि अनुक्रमं प्रचारे संलग्नानि सन्ति। अत्र क्रमे भाजपा इति दलस्य तावत् वरिष्ठः प्रचारकः केन्द्रीय गृहसहकारिता मन्त्री च अमित शाहः अद्य उत्तरप्रदेश-बिहारराज्ययोः निर्वाचनसभाः सम्बोधयेत्। अमित शाहः उत्तरप्रदेशे जनसभाद्वयम् अथ बिहारराज्ये एकां जनसभाम् उद्बोधयेत्। तत्रैव भाजपेति दलस्य राष्ट्रियः अध्यक्षः प्रचारे तावत् 3 जनसभाः सम्बोधयेत्। कैथलस्थले जनसभायोजनस्य अनन्तरं JP नड्डाः करनालस्थले प्रबुद्धजनकार्यक्रमे सहभागितां समाचरेत्।
लोकसभा निर्वाचनस्य पञ्चमचरणार्थं ह्यः अर्थात् शनिवासरे प्रचारः अवसितः। साम्प्रतम् अवशिष्टाय चरणद्वयाय राजनीतिकदलानि सर्वात्मना प्रयतन्ते। अत्र क्रमे विपक्षिसंयुतिसम्बद्धौ कांग्रेस नेता राहुल गान्धी अथ समाजवादी पार्टी दलस्य राष्ट्रीयाध्यक्षः अखिलेश यादवः अद्य पण्डालिया, प्रयागराज, करचना, मुंगारी इति स्थलेषु संयुतिप्रत्याशिसमर्थने संयुक्तजनसभाः समाचरेताम्। तत्रैव राष्ट्रीयजनतादलस्य नेता तेजस्वी यादवः अपि क्रमशः बिहारराज्यस्य सीवान, पश्चिम चम्पारण, सीतामढ़ी, वैशाली इति स्थलेषु जनसभाः सम्बोधयेत्। श्वः लोकसभा निर्वाचनक्रमे पञ्चमचरणगतं मतदानम् अनुष्ठितं स्यात्। 49 आसनानि आलक्ष्य निर्वाचनायोगेन जनाः आहूताः सन्ति यत्ते बहुसंख्यायां स्वस्वगृहात् बहिः आगत्य मतदानम् अवश्यं कुर्वन्तु, येन शेषचरणवर्ति मतदानप्रातिशत्यं वर्धेत इति। निर्वाचनायोगेन मतदातृवर्गस्य सहभागितां प्रवर्धयितुं सम्बद्धायाः सूचनायाः, प्रेरणायाः च विस्ताराय अवधानं केन्द्रितमस्ति। ध्यातव्यमस्ति यत् आद्य 4 चरणेषु प्रतिशतं प्रायः 67% मतदानं जातम्। आम आदमी पार्टी इत्येतस्य दलस्य पक्षतः राज्यसभा सांसदपदासीनां स्वाति मालीवालम् उद्दिश्य जाते ताडनपरे प्रकरणे दिल्ल्यारक्षिबलेन स्वप्रग्रहः ह्यः अन्ततः दृढः कृतः। वस्तुतः दिल्ल्यारक्षिबलेन ह्यः मुख्यमन्त्रिणः अरविन्द केजरीवालस्य प्राक्तनः निजसहायकः विभव कुमारः निगडितः। इतः पूर्वं स्वाति मालीवालस्य चिकित्सकीयं प्रतिवेदनं समक्षमागतम्। दिल्ल्याः एम्स इत्याख्ये चिकित्सालये चिकित्सापरीक्षायाः परम् एतत् सर्वसमक्षमायातं यत् तस्याः वामपदे, मुखे, दक्षिणनेत्रस्य अधः इत्येवं हि अङ्गचतुष्के आघातस्य पुष्टिः तत्तत् चिह्नैः जाता अस्ति इति। आपदलपक्षतः राज्यसभा सांसदपदासीनां स्वाति मालीवाल इत्येतां विरुध्य ताडनारोपिणः विभवकुमारस्य निगडनस्य अनन्तरं भाजपा इत्येतद्दलीयः नेता तरुण चुग इत्यसौ आक्षिप्तवान् यत् दिल्ल्याः मुख्यमन्त्रिणः निवासस्थाने अपि महिलानां सम्मानस्य नाशः, तस्याः सुरक्षायाः क्रमे च चीरहरणसमं कृत्यं जातम् इति ध्येयास्पदम्। अधुना तावत् केजरीवालः प्रष्टव्यः यत् कस्य निर्देशानुसारं स्वातिमालम् उद्दिश्य एवं ताडनादिकं जातम् इति। दिल्ली के मुख्यमंत्री अरविंद केजरीवाल के निवास पर महिला सम्मान व महिला सुरक्षा का सरेआम चीरहरण हो रहा। अपनी ही सम्मानीय सांसद को लाते मारी जा रही थी, छड़ी से पीटा जा रहा था, पैरों से कुचला जा रहा था और वो तड़प तड़प कर दया की अपील कर रहे थे। अब तो मेडिकल रिपोर्ट में भी उनके चेहरे व शरीर पर अंदरूनी चोटों के तथ्य सामने आए हैं। मैं केजरीवाल साहब से कहूंगा कि खुद प्रेस के सामने आकर सच बताएं कि क्या राज्यसभा सांसद स्वाति मालीवाल पर जो आपके निजी सचिव ने हमला किया है वो किसके कहने पे किया है। कांग्रेस दलपक्षतः अपि स्वाति मालीवालस्य एतस्मिन् प्रकरणे आप इत्येतत् दलं भत्सनां सम्मुखीकरोति। कांग्रेस दलीयः नेता सांसदः च अधीर रंजन चौधरी इत्यसौ स्वाति मालीवाल इत्यस्याः प्रकरणे आघातपुष्ट्यनन्तरम् आप इत्येतत् दलं वाचा काठोर्येण प्रहृतम्। कांग्रेस नेता उक्तवान् यत् अतीव अन्यायः एषः, अथ एतस्मिन् विषये अन्वीक्षणं करणीयमिति। नारी प्रपीडनस्य अधिकारः न कस्यचित् पार्श्वे अस्ति इति। देशस्य मुख्यः आर्थिकपरामर्शदः वी अनंत नागेश्वरन् इत्येषः उक्तवान् यत् प्रशासनकौशलविकासमाध्यमेन आजीविकासर्जनसमाह्वानानां सम्मुखीकरणार्थं गम्भीरतया कार्यं समाचर्यमाणमस्ति। सः एतदपि उक्तवान् यत् कोविड महामार्याः अनन्तरम् आजीविकासर्जनं संवर्धितमस्ति। विशेषतः विनिर्माणक्षेत्रे आजीविकायाः अधिकावसराः अपि समुत्पादिताः। The reverse migration that happened during the COVID years is actually returning to normalcy, and there is employment generation. If you look at the data in 21-22 and 22-23, which wasn't the case before, manufacturing sector, having put its balance sheet O's behind it, has started generating jobs. And also the growth in the real estate sector from the lows of 2018-19, etc., is also leading to job creation in the construction sector. And as I pointed out in my presentation,
the combination of better physical digital infrastructure and the balance sheets, I think should show us if in the coming years that employment generation challenge will largely get addressed, but there is still work to be done, which is about skilling and employability. साम्प्रतम् आयुर्वेदोत्पादैः सम्बद्धा वार्ता। ध्यातव्यमस्ति यत् पतञ्जल्यायुर्वेदस्य येषाम् उत्पादानां विज्ञापनानां च विरुद्धम् अचिरादेव या याचिका प्रस्तुता आसीत् तेषाम् उत्पादानां विक्रयणं साम्प्रतं प्रतिबन्धितमस्ति। पतञ्जल्यायुर्वेदस्य भ्रामकविज्ञापनसम्बद्धे प्रकरणे उच्चतमन्यायालयीये वादश्रवणकाले न्यायाधीशया हिमा कोहली इत्येतया उक्तमासीत् यत् पतञ्जल्यायुर्वेदः एतेषाम् औषधीयोत्पादानां भण्डारविषये सप्ताहत्रयाभ्यन्तरे शपथपत्रं प्रदद्यात् इति। उच्चतमन्यायालयेन एतदपि उक्तमासीत् यत् बाबा रामदेव इत्येतेन अन्ताराष्ट्रियस्तरे योगस्य प्रचारार्थं यद्यपि बहु किमपि कृतवान् अस्ति, परन्तु एष भिन्नः विषयः यत् उपभोक्तृवर्गमालक्ष्य औषधक्रयणविषयः अपि महत्त्वपूर्णः, अतः अत्र प्रमादः न कथमपि सोढुं शक्यते इति। भारतस्य किं वा समग्रस्य विश्वस्य एव कृते अन्तर्जालाधृतायां सुरक्षायां सततं जायमानं दुर्बलत्वम् अतीव गम्भीरसमस्यारूपत्वम् अवाप्नोति। परन्तु अन्तर्जालाधृतां सुरक्षां दृढयितुं प्रशासनं निरन्तरं संलग्नमस्ति। एतस्मादेव कारणात् गतेषु वर्षेषु अन्तर्जालाधृतायां सुरक्षायाम् आक्रमणप्रकरणेषु न्यूनता जाता। वैश्विकान्तर्जालाधृतसुरक्षासमाधानप्रदातृसंस्थायाः सोफोस् इत्यस्याः नवीनतमप्रतिवेदनानुसारं गतवर्षे अर्थात् 23-अधिक-2000तमे वर्षे प्रायः प्रतिशतं 64 भारतीयाः समवायाः रैन्समवेयर इत्यस्य आक्रमणेन प्रभाविताः अभवन्। एतस्मिन् प्रतिवेदने एतदपि उक्तं यत् आक्रमणानाम् एतेषां वर्षानुसारेण न्यूनता अंकिता एव, परन्तु पीडितेषु तेषाम् आक्रमणानां वास्तविकः प्रभावः प्रवर्धितः अस्ति। प्रियवीक्षकाः, अस्मदीयायां डीडी न्यूज़ वाहिन्यां सन्ततं प्रसार्यमाणस्य संस्कृतसाप्ताहिकस्य वार्तावली कार्यक्रमस्य पुनः प्रसारणं यथापूर्वं भवद्भिः अद्य प्रातः एव 7:30 द्रष्टुं शक्यते। सद्गुणज्ञाः सुयोजकाः। भारतस्य दिव्य सन्यास परंपरायाः यतिवृन्दैः लोकैः च सम्पूर्णदेशे आचार्य शङ्करस्य प्रकटोत्सवः आचर्यते। धृतमेव विधेहि कृपां सहजाम्। श्लोकार्धेन प्रवक्ष्यामि यदुक्तं ग्रन्थकोटिभिः। ब्रह्म सत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।